नारायणीयम् 66வது दशकं रासक्रीडै उपयातानां सुदृशां कुसुमायुधबाणपातविवसानाम् अभिवाञ्छितं विधातुं कृतमतिरपिता जगात वाममिव गगनगतं मुनिनिवहं श्रावयितुं जगितकुलवधूधर्मम् धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणी मेनीदृशः परं दीनाः मामा करुणा सिन्धो परित्यजेत् यतिचिरं विलेपुष्टाः तासां रुदितैर्लपितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तो यमुनापुलिनेषु काममभिरन्तुं चन्द्रकरस्यन्दलस सुन्दर यमुना तटान्तवीथीषु गोपीजनोत्तरीयैरापादितसंस्तरैर्न्यषीदस्वं सुमधुरनर्मलापनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वमङ्गनालोकमाकुली च कृशे वासो हरणदिने यद्वासो हरणं प्रतिश्रुतं तासां तदपि विभो रसविवश स्वान्तानां कान्तसुभ्रुवामददाः कन्दलितगर्मलेशं कुन्दमृदुस्मेरवक्त्रपातोजं नन्दसुतत्वां त्रिजगत् सुन्दरमुपगूह्य नन्दिता बालाः विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमय तत्र पुनः सङ्गमेऽपि चित्रमिदं राधातुङ्गपयोदर साधुपरीरम्भलोलुपात्मानम् आराधये भवन्तं पवनपुराधीश समय सकलगदान् गुरुवायूरप्पा चरणं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।